श्रीमद्भारतवैभवपञ्चकम्। सरस्वती विभूषणं च शक्तिपौत्रनिर्मितं भयापहं भवाब्धितारणैकसाधनं परम्। यदस्ति चाप्रतर्क्यमत्र तच्च सर्ववाङ्मये नमामि भारतं महत् सुपुण्यसारसङ्ग्रहम्। अधर्मजालनाशकं सधर्ममार्गदर्शकं पुराणरत्नभासितं जगद्धितैकसाधनम्। जयेतिहासमुत्तमं सनातनस्य मार्गदं नमामि भारतं महत् समस्तवेदसम्मितम्। विशालबुद्धिनिर्मितं विमुक्तिमार्गदायकं त्रिलोकपूजितं परं च सूक्तिरत्नसागरम्। चतुर्विधार्थदायकं पवित्रकं च सुन्दरं नमामि भारतं मुदा कलिप्रभावनाशकम्। गभीरतत्त्वबोधकं च धर्मशास्त्रसङ्ग्रहं नृणां जयप्रदं शुभं विवेकबुद्धिवर्धनम्। शिवप्रदं सुरार्चितं विनीतिशास्त्रबोधकं नमामि भारतं सदा सुभक्तिमुक्तिदायकम्। यतः स कृष्णदेवराट् विराजते स्वमायया जगद्गुरुरथ स्थितः प्रबोधयन्तमर्जुनम्। विशेषभोगभाग्यशान्ति सौख्यसम्प्रदायकं नमामि भारतं सदा समस्तलोकपावनम्। नमामि भारतं सदा समस्तलोकपावनम्। समस्तलोकपावनम्। समस्तलोकपावनम्।